ओम मुनित्रयं नमस्कृत्य लोक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। एकशेषप्रकरणे वयं स्मः। गतपाठः चतुर्थः पाठः अस्य प्रकरणस्य प्रवृत्तः। तत्र पिता मात्रा इति सूत्रं पठितं। मात्रा सहोक्तौ पिता वा शिष्यते, पिता च माता च पितरौ माता पितरौ वा इति उदाहरणं निर्मितं। ततः सूत्रं पठितं श्वशुरः श्वश्र्वा इति। तत्र श्वश्र्वा सहोक्तौ श्वशुरः वा शिष्यते तल्लक्षणः एव विशेषश्चेत् इति सूत्रार्थः दृष्टः। श्वश्रूश्च श्वशुरश्च श्वशुरौ अपि च श्वश्रूश्वशुरौ इति उदाहरणद्वयं दृष्टं। ततः त्यदादीनि सर्वैर्नित्यम् इति सूत्रं पठितं। सर्वैः सहोक्तौ त्यदादीनि नित्यं शिष्यन्ते इति तस्य अर्थः दृष्टः। स च देवदत्तश्च तौ इति उदाहरणं दृष्टं। त्यदादीनां यतः सहोक्तौ यत्परं तच्छिष्यते इति वार्तिकं पठितं। सः च यश्च यौ इति उदाहरणं दृष्टं। या सा च या च ये इति उदाहरणान्तरं दृष्टं। पूर्वशेषोऽपि दृश्यते इति भाष्यानुसारं सः च यश्च तौ इत्यपि प्रयोगः दृष्टः। ततः त्यदादितशेषे पुन्नपुंसकतो लिङ्गवचनानि इति वार्तिकं पठितं। तस्य च त्यदादीनां स्त्रीशेषेऽपि सह विवक्षितेषु यः पुमान् यच्च नपुंसकं तद्वशेन लिङ्गप्रतिपादकानि भवन्ति इत्यर्थः। कानि इति आकाङ्क्षायां तत्र त्यदादीनि सम्बध्यन्ते इति वार्तिकस्य तस्य अर्थः दृष्टः, उदाहरणं दृष्टं। सा च देवदत्तश्च तौ इति। ततः परं तच्च देवदत्तश्च यज्ञदत्ता च तानि, अत्रापि नपुंसकलिङ्गं यद्भवति तस्य पुन्नपुंसकयोः तु परत्वात् नपुंसकं शिष्यते इति अस्माभिः अस्याः पङ्क्तेः अपि समन्वयनं कृतं। तच्च देवदत्तश्च ते इत्यत्रापि नपुंसकलिङ्गं यद्वर्तते तस्यैव एकशेषः भवति। क्व वार्तिके नपुंसक इति शब्दस्य परत्वात् इति दृष्टं। ततः परम् अस्माभिः वार्तिकम् अद्वन्द्वतत्पुरुषविशेषणानामिति वक्तव्यम् इति वार्तिकम् अधुना पठ्यमानं वर्तते। तत्र कश्चन विचारः कृतः, किञ्चन चिन्तनं कृतं। वार्तिकस्य पदच्छेदः, अर्थः एतावत्पर्यन्तम् अस्माभिः दृष्टम्। इदानीम् अग्रे वयम् इतोपि अस्मिन् विषये द्रक्ष्यामः। अग्रे तावत् अधुना अस्य वार्तिकस्य सकृत् इतोपि अर्थं संस्मृत्य उदाहरणे वयं प्रवृत्तिं कुर्मः। वार्तिकमिदं निषेधं विधत्ते। कस्य निषेधं विधत्ते इति जिज्ञासायां वयं जानीमः यत् इतः पूर्वं यद् वार्तिकम् अस्माभिः पठितं, त्यदादितशेषे पुन्नपुंसकतो लिङ्गवचनानि इति वार्तिकया या व्यवस्था उक्ता तस्याः व्यवस्थायाः क्वचित् निषेधः उच्यमानः वर्तते। सः निषेधः क्व उच्यमानः वर्तते चेत् द्वन्द्वे तत्पुरुषे च, नाम द्वन्द्वस्य विशेषणं यद् वर्तते तत्पुरुषस्य च यद् विशेषणं वर्तते तद्विषये अयं नियमः न प्रवर्तते। कः नियमः? त्यदादितशेषे पुन्नपुंसकतो लिङ्गवचनानि इति। अतः अद्वन्द्वतत्पुरुषविशेषणानामिति वक्तव्यमित्यस्य अस्माभिः तत्र अर्थः अपि दृष्टः व्याख्यातुः अनुसारेण।
द्वन्द्वतत्पुरुषविशेषणानां त्यदादिनां स्त्रीशेषे त्यदादितशेषे पुंनपुंसकतो लिङ्गवचनानि इत्येतन्न भवति इत्यर्थः इति वार्तिकस्य अर्थः दृष्टः। इतोपि उदाहरणे अस्य वार्तिकस्य प्रयोजनम् अर्थश्च स्पष्टः भविष्यति। तत्र किं कथयति अग्रे? द्वन्द्वे उदाहरति इति कथयति। तत्र उदाहरणं दत्तं, कुक्कुटमयूर्यौ इमे। तत्र प्रकृते द्वन्द्वः वर्तते इति वयं जानीमः। कुक्कुटश्च मयूरी च इति च द्वन्द्वस्थम् इदम् उदाहरणम् अस्माभिः पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यत्र विस्तरेण पठितं वर्तते इति वयं जानीमः। कथयति, अयञ्च इयञ्च इमे इत्यत्र त्यदादितशेषे इति त्यदादितशेषे नाम त्यदादितः शेषे पुंनपुंसकतो लिङ्गवचनानि इति वार्तिकमिति। अयञ्च इयञ्च इमे इत्यत्र त्यदादितशेषे इति पुंलिङ्गत्वं न भवति। एवं खलु? यथा सा च देवदत्तश्च तौ, एवमेव अयञ्च इयञ्च इमौ इति न भवति। किन्तु विशेष्य निघ्नतैव, नाम विशेष्य पदं यद् वर्तते तस्य यल्लिङ्गं वर्तते तदेव लिङ्गं प्रकृते एकशेषात् परम् अवशिष्टस्य भवति इत्यर्थः। एवं खलु? तर्हि मयूरुकुक्कुट्यौ, तत्र कुक्कुटश्च मयूरी च एवं रीत्या विग्रहं कुर्मः। तस्य विशेषणभूतौ एतौ द्वौ शब्दौ कौ अयम् इयं च। अयम् इति कुक्कुट इति शब्दस्य विशेषणं वर्तते, इयम् इति मयूरी इत्यस्य शब्दस्य विशेषणं वर्तते। एवं खलु? अतः तत्र वार्तिकेन पुंनपुंसकतः लिङ्गवचनानि इति यद् उक्तं तत् प्रकृते न भवति। कुतः? यतः अत्र एका स्त्री पठिता वर्तते, एकः पुमान् पठितः वर्तते। स्त्री वर्तते इयं, यच्च मयूरी इत्यस्य विशेषणं वर्तते, पुमान् अस्ति अयं, यश्च कुक्कुटः इत्यस्य विशेषणं वर्तते। परन्तु प्रकृते पुमान् न अवशिष्यते। नाम तत्र द्वन्द्वः यः कृतः वर्तते खलु, कुक्कुटमयूर्यौ, तत् कस्मिन् लिङ्गे वर्तते? तत् स्त्रीलिङ्गे वर्तते। अनयोः विशेषणं किं? विग्रहे तु अयञ्च इयञ्च इति विशेषणं। यदा तत्र यदा शेषः क्रियते, उभयोः कश्चन शेषः क्रियते, तदा तत्र शेषे सति द्वन्द्वस्य विशेष्यरूपस्य यल्लिङ्गं तदेव लिङ्गम् अवशिष्टस्यापि भवति। एवं खलु? अयञ्च इयञ्च उभयत्रापि इदम् इत्येव खलु शब्दः वर्तते। अतः तत्र वस्तुतः उभयोः इदम् इत्येव अवशिष्टमिति कुतः? तत्र अस्माभिः पठितं खलु, त्यदादिनां यतः सः उक्तौ यत् परं शिष्यते। अत्र तु परं पूर्वं किमपि नास्ति, यतः एकः एव शब्दः वर्तते। एवं खलु? तर्हि नपुंसकम् अनुपुंसकेनैकवच्चास्यान्यत्र स्याम् इति। तर्हि नपुंसकस्थम् इदम् इति अवशिष्येत। अपि च त्यदादितशेषे, नाम त्यदादितः यः शिष्यते
त्यादितः इति तत्र षष्ठीविभक्तिः वर्तते। शेषे पुन्नपुंसकतो लिङ्गवचनानि, प्रकृते तु उभयत्रापि इदम् इत्येव वर्तते। अतः शेषः तत्र एकस्य भवति, इदम् इत्यस्य भवति। तस्य लिङ्गं तदेव भवति यल्लिङ्गं द्वन्द्वरूपस्य विशेष्यस्य वर्तते। प्रकृते कुट्मयूर्यौ इति पर्वल्लिङ्गं द्वन्द्वौ तत्पुरुषयोः इति वचनात् कस्मिन् लिङ्गे वर्तते इति चेत् स्त्रीलिङ्गे वर्तते। स्त्रीलिङ्गे अस्ति इति कृत्वा प्रकृते अस्य विशेषणत्वेन शब्दः यः अवशिष्टः वर्तते इदं, तस्य लिङ्गं स्त्रीलिङ्गमेव भविष्यति। अतः तत्र किम् उक्तं, मयूरुकुक्कुट्यौ इमे। तत्र त्यदादितशेषे पुंसकतो लिङ्गवचनानि इत्यनेन पुंस्त्वं न भवति। मयूरुकुक्कुट्यौ इमौ इति एवं रीत्या पुल्लिङ्गता न भवति, परन्तु तत्र द्वन्द्वस्य यद् लिङ्गं वर्तते तदेव लिङ्गम् एतस्यापि वर्तते इत्यर्थः। एवं खलु इति अस्ति विशेषः। कथयति अग्रे, यद्यपि अत्र कश्चन विचारः अस्ति, तस्मिन् विचारे किञ्चित् अग्रे, नाम एतावत्पर्यन्तं तु यद्यपि सिद्धं, मुख्यं कार्यं यदस्ति तत्तु सिद्धं, परन्तु अग्रे कश्चन अतिरिक्तः अपि विचारः, न एतत् सम्बद्धः एव, परन्तु इतोपि कश्चन विचारः उच्यमानः वर्तते। अतः तं विचारं पठामः। उदाहरणस्य तु सिद्धिः जाता वर्तते। किं कथयति, यद्यपि द्वन्द्वे उभयपदार्थप्रधानत्वात्, द्वन्द्वे उभयपदार्थप्रधानत्वं भवति इति वयं जानीमः। यद्यपि अग्रिमेव प्रकरणे तद्विषये वदिष्यति, परन्तु सामान्येन परिचयदृष्ट्या पूर्वम् उक्तमासीत्। समासारम्भप्रकरणे उक्तमासीत्। अतः तत् कथयति, यद्यपि द्वन्द्वे उभयपदार्थप्रधानत्वात् उभयमपि विशेष्यम्, एवं खलु, नाम तत्र विद्यमानं कुक्कुट इति पदमपि विशेष्यं, कुक्कुटः इति पदमपि विशेष्यं, मयूरी इति पदमपि विशेष्यं भवितुमर्हति। कुतः, उभयपदार्थद्वयस्यापि प्राधान्यं वर्तते। तथापि पर्वल्लिङ्गम् इति परपदलिङ्गत्वात्, पर्वल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति अस्माभिः पठितं वर्तते, इति परपदलिङ्गत्वात् तदधीनतैव विशेषणस्य इति बोध्यम्। अतः तदधीनता एव विशेषणस्यापि प्रकृते भवति इति इत्यर्थः। एवं खलु। अतः मयूरुकुक्कुट्यौ इमे इत्येव उच्यते। मयूरुकुक्कुटौ कुक्कुटमयूर्यौ इमे इत्येव उच्यते। कुक्कुटमयूर्यौ इमौ इति न उच्यते। अग्रे कथयति, न च अयञ्च इयञ्च इत्यत्र, अयं कस्य विशेषणं, कुक्कुटस्य विशेषणं, इयं कस्य विशेषणं, मयूर्याः विशेषणम्। अतः कथयति, न च अयञ्च इयञ्च इत्यत्र स्त्रीशेषः एव न भवति। पुमान् स्त्रिया इत्युक्तत्वात्, स्त्रिया तत् पुमान् अवशिष्यते इत्युक्तत्वात्। अतः पुन्नपुंसकतः लिङ्गविधेः प्रसक्तिः कथमिति वाच्यं। नाम पुमान् स्त्रिया इत्यनेन प्रकृते एकशेषः न भवति, नाम स्त्रियः शेषः एव न भवति, स्त्रीशेषः एव न भवति। तर्हि पुमान् स्त्रिया इत्यनेन किमुच्यते, नाम स्त्रिया पुमान् अवशिष्यते। तर्हि स्त्रियः शेषः कुतः अत्र। अतः कथयति, अतः अग्रे कथयति, अतः नपुंसकतः पुन्नपुंसकतः लिङ्गविधेः प्रसक्तिः कथमिति वाच्यं। यदा स्त्रीशेषः एव नास्ति, पुमान् एव विशिष्यते इति यद् उक्तं वर्तते, एवं किल। तत् पूर्वं मया यदुक्तं नपुंसकमनुपुंसकं, तस्य तु प्रवृत्तिः नास्ति अत्र। अतः तत् किञ्चित् परिष्कुर्वन्तु। कुतः, अत्र उभयमपि नपुंसकलिङ्गस्थं किमपि नास्ति एव, एवं खलु। एकः अयम् इति पुल्लिङ्गे वर्तते, अपरं पदम् इयम् इति स्त्रीलिङ्गे वर्तते। अतः नपुंसकमनुपुंसक इत्यस्य तु अत्र प्रसङ्गः एव नास्ति, भवतु नाम। तर्हि
किं कथयति न च नाम पुमान् स्त्रिया इत्यनेन तत्र पुमान् यः भवति तस्य एकशेषः खलु भवेत्, तस्य शेषः खलु भवेत्, स्त्रीशेषस्तु प्रकृते न स्यात् इति उच्यते। अतः पुन्नपुंसकतः लिङ्गविधेः प्रसक्तिः कथमिति वाच्यम्। तर्हि तिदादिशेषे पुन्नपुंसकतो लिङ्गवचनानि इत्यस्य प्रसक्तिः न स्यात् इति तन्न वक्तव्यमिति। कुतः कथयति परवल्लिङ्गम् इति हि द्वन्द्वतत्पुरुषयोः परवल्लिङ्गविधिः। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन परवत् लिङ्गविधिः विधीयते। केन? परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति। अतः द्वन्द्वविशेषणस्य तत्पुरुषविशेषणस्य च अनुप्रयोगे तदेव लिङ्गम् इति भाष्यकैयटयोः स्थितम्। नाम द्वन्द्वविशेषणत्वेन अत्र इदं शब्दस्य अनुप्रयोगः कर्तव्यः अथवा तत्पुरुषविशेषणस्य इदम् इत्यादि शब्दानाम् अनुप्रयोगः कर्तव्यः। तत्र तदेव लिङ्गं भवति। तदेव नाम किं? नाम पुमान् स्त्रिया इत्यनेन पुंसः एव अवशेषः भवति, स्त्रीशेषः तु न भवति इति। अपि च प्रकृते यः विषयः आरब्धः वर्तते नाम अद्वन्द्वतत्पुरुषविशेषणानाम् इति वक्तव्यं। नाम तत्र द्वन्द्वविशेषणस्य तत्पुरुषविशेषणस्य विशेषणस्य च निषेधः यः कृतः वर्तते, एवं खलु। अतः एतादृशं विधानम् एव प्रकृते द्वन्द्वविशेषणस्य अनुप्रयोगे अथवा तत्पुरुष प्रयोगस्य इदम् इत्यादि शब्दानाम् अनुप्रयोगे इदं विधानमेव लिङ्गं भवति इति भाष्यकैयटयोः उक्तं वर्तते। ततः किं कथयति अग्रे? ततश्च कुक्कुटमयूर्यौ इमे इति उदाहरणे अयञ्च इयञ्च इति विग्रहे पुमान् स्त्रिया इति पुंशेषेऽपि सत्यम् अङ्गीकुर्मः। पुमान् स्त्रिया इत्यनेन पुंलिङ्गस्य एव शेषः भवति, अङ्गीकुर्मः। स्त्री नावशिष्टा, पुमान् एव अवशिष्यते, अङ्गीकुर्मः। इदमिति शब्दः यः अवशिष्टः कयोः? अयञ्च इयञ्च। तत्र पुंलिङ्गस्थः इदमिति शब्दः अवशिष्टश्चेदपि पुंशेषे अपि परवल्लिङ्गम् इति विशेषणत्वात् स्त्रीलिङ्गत्वे सति नाम परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति तत्र द्वन्द्वे विद्यमानस्य अथवा तत्पुरुषे विद्यमानस्य यल्लिङ्गं तदेव लिङ्गम् अस्य अवशिष्टस्य पुंसः अपि भवति इति तस्य त्यदादितशेषे इति पुंवत्वं प्राप्तं। स्त्रीलिङ्गत्वं तु प्राप्तं केन? विशेष्यलिङ्गानुसारेण। विशेष्यं किं वर्तते? मयूर्यौ, तच्च स्त्रीलिङ्गे वर्तते। तेन स्त्रीलिङ्गत्वं प्राप्तं कस्य? अवशिष्टस्य इदम् इत्यस्य स्त्रीलिङ्गत्वे सति त्यदादितशेषे इति पुंवत्वं प्राप्तमनेन। अतः तस्य स्त्रीलिङ्गत्वम् अस्ति इति कृत्वा त्यदादितशेषे पुन्नपुंसकतो लिङ्गवचनानि इत्यनेन पुंवत्वं प्राप्तं भवति। तन्निषिध्यते। तत् केन निषिध्यते? एतेन वार्तिकेन निषिध्यते। केन? अद्वन्द्वतत्पुरुषविशेषणानामिति वक्तव्यम् इति। एवं खलु? अवगतं खलु? कथयति निषिध्यते इति नानुपपत्तिः इति न अनुपपत्तिः नाम नियमस्य अनुपपत्तिः नास्ति नाम इदं वार्तिकं व्यर्थं नास्ति इति इत्युच्यमानं वर्तते। अवगतं वा? पुनः वदामि एकवारं ध्यानेन शृण्वन्तु। तत्र आक्षिप्यते भोः पुमान् स्त्रिया इत्यनेन तु पुमान् एव खलु अवशिष्यते। पुमान् एव अवशिष्टः तर्हि त्यदादितशेषे पुन्नपुंसकतो लिङ्गवचनानि इत्यस्य प्रवृत्तिरेव नास्ति, किं तस्य निषेधेन इति उच्यते खलु। तत्र मतिं कुर्वन्तु अवधाने। तर्हि तत्र उच्यते अस्तु पुमान् एव तत्र शिष्टं भवतु नाम, परन्तु तत्र विशेष्यलिङ्गतानुसारं तस्य स्त्रीत्वं भवति। तत् स्त्रीत्वं प्रबाध्य तत्र त्यदादितशेषे पुन्नपुंसकतो लिङ्गवचनानि इति प्राप्यमाणं भवति। कुतः? यतः तत्र यः शिष्टः वर्तते तस्मिन् एकं लिङ्गं पुंलिङ्गस्यापि आसीत् खलु, अयञ्च इयञ्च।
अतः वार्तिकबलात् तत्र निषेधः प्राप्यते, पुल्लिङ्गत्वस्य च प्राप्तिः जायते। तस्य बाधनाय इदं वार्तिकं यद् वर्तते अद्वन्द्वतत्पुरुषविशेषणानाम् इत्यस्य चारितार्थ्यं वर्तते इति कथयति। अतः अनुपपत्तिः नास्ति, नाम इदं वार्तिकं यद् वर्तते तस्य अनुपयुक्तता नास्ति, उपयुक्तता एव वर्तते, विचिन्त्य एव इदं वार्तिकं लिखितं वर्तते इत्यर्थः। एवं खलु। ततः अग्रे कथयति, क्वचिन् मूलपुस्तकेषु तु मयूरी कुक्कुटौ इमौ इत्यपि दृश्यते। मूलपुस्तकानि यानि वर्तन्ते, इदानीम् एतेन मूलपुस्तकानि कानि दृश्यमानानि सन्ति इति तु द्रष्टव्यम्। एषः मातृकाणां विषये कथयन् अस्ति वा, अथवा सिद्धान्तकौमुद्याः मूलम् एव येषु पुस्तकेषु वर्तते तद्विषये कथयन् अस्ति वा इति। एवं खलु। मयूरी कुक्कुटौ इमौ इत्यपि दृश्यते, यथा अत्र मूले अपि अस्ति एव, पश्यन्तु। कुक्कुटमयूर्यौ इमे इति उदाहृत्य अग्रे किं कथितं, मयूरी कुक्कुटौ इमौ इति खलु दृश्यते। एवं खलु। नाम इत्यपि दृश्यते इति प्रयोगः अपि दृश्यते, यथा अत्रापि वर्तते। क्वचिन्न दृश्यते, क्वचिन्न दृष्टः स्यात्। इदम् उदाहरणं यद् अपरम् उदाहरणं यद् दत्तं, मयूरकुक्कुटौ इमौ इति क्वचिन्नापि दृष्टं स्यात्, परन्तु यद् दृश्यमानं वर्तते तस्य विषये अपि चिन्तनम् एषः करोति। किं कथयति, तत्तु नाम मूलपुस्तकेषु यद् इदम् अन्यदुदाहरणं दृश्यते, किं मयूरी कुक्कुटौ इमौ, तत्तु प्रकृतानुपयुक्तं, प्रकृते तद् अनुपयुक्तं वर्तते। तस्य नाम प्रकृते उपयोगः नास्ति, सन्दर्भानुसारं तस्य प्रकृते तस्य प्रकृते प्रयोजनं नास्ति। कुतः, यः विचारः प्रकृते जायमानः वर्तते सः विचारः पुन्नपुंसकतोलिङ्गवचनानि त्यदादितशेषे पुन्नपुंसकतोलिङ्गवचनानि इत्यस्य निषेधः च यः उच्यमानः वर्तते पुरुषविशेषणानाम् इति वक्तव्यम् इति एतत् वार्तिकयोः मध्ये अस्य उदाहरणस्य सङ्गतिः न भवति, सम्बन्धः नास्ति। कुतः नास्ति तदग्रे कथयति। अतः एव उक्तवान्, किं प्रकृते अनुपयुक्तं, नाम तस्य कृते अनुपयुक्तता वर्तते, अत्र तस्य प्रयोगः नाम उपयोगः नास्ति, नाम सन्दर्भानुसारं तद् उदाहरणत्वेन अत्र न युज्यते इति कथयति। किमर्थं न युज्यते, तु सकारणं वदिष्यति अग्रे। किं कथयति, अत्र मयूरी कुक्कुटौ इति द्वन्द्वार्थस्य पुल्लिङ्गतया इयञ्चायञ्च इमौ खलु तद्विशेषणस्य अनुप्रयुज्यमानस्यापि पुमान् स्त्रिया इति परिशिष्टस्य पुल्लिङ्गस्य इदं शब्दस्य स्त्रीत्व अप्रसक्त्या तत्र त्यदादितशेषे इति पुंस्त्वविधेः अप्रवृत्तत्वेन द्वन्द्वतत्पुरुषविशेषणानाम् इति निषेधस्य अनुपयोगात्। अवगतं वा न वा? ध्यानेन पठन्ति शृण्वन्ति चेत् अवगम्यते। किमस्ति एतदुदाहरणं, मयूरी कुक्कुटौ इति अस्ति। कथं तत्र नाम मयूरी च कुक्कुटश्च इति खलु द्वन्द्वः खलु तत्र भवति, मयूरी कुक्कुटौ इति। तत्र च पुमान् स्त्रिया इत्यनेन शेषः कर्तव्यः। कः अवशिष्यते? पुमान् एव खलु अवशिष्यते। सः कः? अयम् इत्यस्मिन् शब्दे विद्यमानः इदमिति अवशिष्यते, तस्य शेषः। सः आदौ एव पुल्लिङ्गे वर्तते, एवं खलु। सः आदौ एव पुल्लिङ्गे वर्तते, किञ्च त्यदादितशेषे पुन्नपुंसकतोलिङ्गवचनानि। तत्र शेषः कस्याश्चित् स्त्रियः न जातः एव वर्तते, सः तु आदौ एव पुल्लिङ्गे वर्तते। तर्हि तस्य पुल्लिङ्गस्य पुल्लिङ्गविधानेन नास्ति प्रयोजनं। पुनः
तस्य लिङ्गान्तरमेव यदि न प्राप्यमाणं वर्तते तर्हि अद्वन्द्वतत्पुरुषविशेषणानाम् इत्यस्य तत्र अपेक्षा अपि नास्ति। नाम त्यदादितशेषे इत्यनेन वार्तिकेन या कापि अत्र आपत्तिरेव न जायमाना वर्तते, तर्हि अद्वन्द्वतत्पुरुषविशेषणानामपि अत्र सम्बन्धः नास्ति। अतः इदम् उदाहरणमत्र क्वचिदेव पुस्तकेषु दृश्यते, वस्तुतः अस्य प्रकृते प्रवृत्तिः नास्ति एव इति एतया पङ्क्त्या स्फुटीकरोति। भवन्तः स्वयमपि चिन्तनं कुर्वन्तु। व्याख्यातुः पङ्क्तिः सरला एव अस्ति। यथा यथा विचारः अस्माभिः कुक्कुटमयूर्यौ इमे इत्यत्र कृतः, किं सः विचारः मयूरी कुक्कुटौ इमौ इत्यत्रापि सम्भवति वा, स्वयमेव भवन्तः ज्ञास्यन्ति। सत्यं तद्वार्तिकं तु प्रकृते न प्रवर्तते एव इति। तर्हि त्यदादितशेषे इति वार्तिकस्य प्रवृत्तिरेव नास्ति, तर्हि अद्वन्द्वतत्पुरुषयोः इत्यस्य उदाहरणत्वेनपि मयूरुकुक्कुट्यौ इति उदाहरणं पठितुं न युज्यते इति। समीचीनम्। अस्तु, इति तु त्यदादितशेषे पुन्नपुंसकतः लिङ्गवचनानि इति द्वन्द्वविशेषणे तस्य वार्तिकस्य प्राप्तौ सत्याम् अद्वन्द्वतत्पुरुषविशेषणानाम् इत्यत्र द्वन्द्वस्य निषेधसन्दर्भे अस्माभिः इदं पठितं। तस्य उदाहरणं दृष्टं द्वन्द्वपक्षे, द्वन्द्वनिषेधपक्षे। इदानीं तत्पुरुषनिषेधपक्षे अग्रे उदाहरति। तत् कथयति व्याख्याता। किं कथयति? तत्पुरुषे उदाहरति। तत्पुरुषे किम् उदाहरति? तच्चेति इति। किं कथयति? मूले पश्यन्तु। तच्च सा च अर्धपिप्पल्यौ ते इति। प्रकृते तत्पुरुषः वर्तते। अर्धपिप्पल्यौ इत्यत्र पश्यन्तु। अत्र अग्रे बहु विचारः अस्ति, ततः पूर्वमपि अहं सरलं विषयं कथयामि। अर्धपिप्पल्यौ इत्यत्र तत्पुरुषः वर्तते। समीचीनं। तस्य विशेषणम् अपि स्त्रीलिङ्गे एव भवति। अर्धपिप्पल्यौ ते, ताः, सा ते ताः इति वयं जानीमः खलु स्त्रीलिङ्गे प्रयोगान्। अतः ते अर्धपिप्पल्यौ इति तत्पुरुषस्थः प्रयोगः वर्तते, प्रथमाविभक्तिः वर्तते, द्विवचनं वर्तते, स्त्रीलिङ्गञ्च वर्तते। अर्धपिप्पली इति प्रयोगः अस्माभिः अर्धन्नपुंसकम् इत्यत्र साधितः आसीत् इति भवन्तः स्मरेयुः इति विश्वसिमि। एतस्य च प्रयोगस्य विशेषणपदं प्रकृते ते इति वर्तते। अतः ते इत्यत्र तत्र स्त्रीलिङ्गत्वमेव भवति। नाम यथा गत उदाहरणे पश्यन्तु, कुक्कुटमयूर्यौ एतस्य विशेषणम् इमे इति स्त्रीलिङ्गे एव वर्तते। कुतः? कुक्कुटमयूर्यौ इति विशेष्यपदं स्त्रीलिङ्गे एव अस्ति इति कृत्वा, एवमेव प्रकृते अपि अर्धपिप्पल्यौ इति स्त्रीलिङ्गे तत्पुरुषे विद्यमानम् इदं पदं स्त्रीलिङ्गे वर्तते। अतः अस्य स्त्रीलिङ्गस्य विशेषणपदम् अपि तस्मिन्नेव वचने तस्मिन्नेव लिङ्गे च भवति ते इति। प्रकृते अपि त्यदादितशेषे पुन्नपुंसकतो लिङ्गवचनानि इत्यस्य प्राप्तिः भवति, परन्तु यदि तस्य प्रवृत्तिः स्यात् तर्हि प्रकृते ते इति नपुंसकलिङ्गे स्यात्, परन्तु ते इति स्त्रीलिङ्गे अपेक्षितः। नपुंसकलिङ्गे अपि तत्ते तानि इति रूपाणि भवन्ति खलु, परन्तु अत्र स्त्रीलिङ्गे एव अपेक्षितः इति कृत्वा तत्र तस्य वार्तिकस्य प्रवृत्तिं प्रबाध्य प्रकृते अद्वन्द्वतत्पुरुषविशेषणानाम् इत्यनेन तत्र स्त्रीत्वमेव भवति। अतः अर्धपिप्पल्यौ ते इत्युच्यते। समीचीनम्। अस्तु, अत्र कश्चन प्रक्रियागतः विचारः व्याख्यात्रा उच्यमानः वर्तते। तम् एकवारं पठिष्यामः। ततः परं विशिष्टं किमपि अवशिष्टं यदि बुद्धौ शङ्कासमाधानादिकम् आयास्यति व्याख्यां पठित्वा तामपि वयम् उपस्थापयिष्यामः। मम मनसि यदि काचित् आगमिष्यति अहम् अत्रैव उपस्थापयिष्यामि। पाठश्रवणानन्तरं भवतां मनसि यदि काचित् जिज्ञासा अथवा कश्चन पूर्वपक्षः अथवा
किमपि अनवगमनविषयः यदि भासेत भवन्तः पश्चादपि समूहेषु अथवा वैयक्तिकरूपेण मामपि प्रष्टुं शक्नुवन्ति। भवतु तर्हि तत्पुरुषे त्यदादितशेषे इत्यस्य वार्तिकस्य प्राप्तेः कस्य तत्पुरुषेपि क्व तत्पुरुषविशेषणे प्राप्तेः पुन्नपुंसकव्यवस्थायां प्राप्तायां तस्य निषेधविषये उदाहरणं पुरस्कृत्य अग्रे कथयति। उदाहरणं तु प्रदत्तमेव, तच्च सा च अर्धपिप्पल्यौ ते इति उक्तमेव। तत्र कथयति तच्चेति। पश्यन्तु व्याख्यातुः एकं पङ्क्तिं ध्यानेन पठन्तः समन्वयनं कुर्वन्तः गच्छामः। किं कथयति? पिप्पल्याः अर्धम् अर्धपिप्पली इति। एवं खलु? अर्धन्नपुंसकम् इति तत्पुरुषः। अयं विषयः अस्माकं कृते नूतनः नास्ति, तत्पुरुषप्रकरणे पठितः अस्ति अयं विषयः। अर्धन्नपुंसकम् इति सूत्रं विस्तरेण तत्र पठितं वर्तते अस्माभिः। अतः अर्धन्नपुंसकम् इति तत्पुरुषः। अग्रे कथयति तत्पुरुषः क्व? अर्धपिप्पली इत्यत्र। अग्रे कथयति अर्धपिप्पली च पिप्पल्यर्धञ्च अर्धपिप्पल्यौ इति। अर्धपिप्पली च पिप्पल्यर्धञ्च अर्धपिप्पल्यौ। प्रकृते अर्धपिप्पली इति स्त्रीलिङ्गे सिद्धं, पिप्पल्यर्धम् इति प्रकारान्तरेण तत्र नपुंसकलिङ्गे अपि प्रयोगः साधितः वर्तते। यद्यपि पिप्पल्यर्धः इति पुल्लिङ्गे भवति, यदा समांशवाची अर्धशब्दः न भवति इति अस्माभिः अर्धन्नपुंसकमित्यत्र पठितं वर्तते। अतः अत्रत्यस्य विचारस्य श्रवणं वा पठनं वा अर्धन्नपुंसकमिति समग्रं सूत्रं पठित्वा आगच्छन्तु, तदा अत्र स्पष्टता भविष्यति। समीचीनं। प्रकृते पिप्पल्यर्धम् इति यत् साधितं वर्तते तत्तु कथम् इति ज्ञातव्यं। कुतः? यतः पिप्पल्यर्धः इति प्रयोगः तत्र साधितः अस्ति, यदि अर्धशब्दः तत्र समांशवाचकत्वेन न स्वीक्रियते। अस्तु, भवतु, समासगतक्लेशः अत्र स्यात्। क्व? पिप्पल्यर्ध नाम पिप्पल्यर्ध इति उदाहरणे। तथापि वयं प्रकृते यः विचारः प्रचलति तं विचारमादाय सद्यः चिन्तनं कुर्मः। पश्चात् भवन्तः समासगतं चिन्तनमपि अत्र कर्तुं शक्नुवन्ति। काचित् संशीतिः यदि स्यात् अवश्यं प्रष्टुं शक्नुयुः। अस्तु, तर्हि किं कथयति? अर्धपिप्पली च पिप्पल्यर्धञ्च अर्धपिप्पल्यौ। समीचीनं। तस्य विग्रहम् अग्रे प्रदर्शयति। तच्च सा च ते इति कथयति। नाम अत्र तद् इत्यस्य सम्बन्धः केन सह वर्तते, सा इत्यस्य सम्बन्धः केन सह वर्तते इति अग्रे कथयन्नस्ति। किं कथयति? तत्र पिप्पल्यर्धशब्दविशेष्याभिप्रायं तद् इति नपुंसकत्वं। नाम उपरि पिप्पल्यर्धं यत् प्रयुक्तं वर्तते तद् नपुंसकलिङ्गे वर्तते। नपुंसकलिङ्गे वर्तते इति कारणात् पिप्पल्यर्धशब्दविशेष्याभिप्रायं तद् इति प्रयुक्तं। क्व? विशेषणत्वेन यत्पूर्वं विग्रहः कृतः। कः? तच्च सा च इति। तर्हि तदिति कस्य विशेषणं? पिप्पल्यर्धम् इत्यस्य विशेषणं। स्पष्टम्? अग्रे आगच्छन्तु। सेति स्त्रीत्वं तु तस्मिन्नेव विग्रहे पूर्वं तच्च सा च इत्यत्र सा इति यत् पठितं, सेति अर्थात् सा इति स्त्रीत्वं तु अर्धपिप्पली इति विशेष्याभिप्रायं। तत् कस्य विशेषणम्? अर्धपिप्पली इत्यस्य। समीचीनम्। अस्तु, अग्रे कथयति अत्र पुमान् स्त्रिया इत्यस्य नैव प्रसक्तिः। एवं खलु? कुतः? पुल्लिङ्गः एव नास्ति। एकमस्ति नपुंसकलिङ्गे तद् इति, अपरमस्ति स्त्रीलिङ्गे सा इति। अतः पुमान् स्त्रिया इत्यस्य प्रकृतिप्रवृत्तिः न भवति। परन्तु अग्रे कथयति किन्तु नपुंसकं नपुंसकेनैकवच्चा स्यान्यतरस्याम् इति नपुंसकं शिष्टम्। नपुंसकस्य एव अत्र शेषः भवति। समीचीनं। तद् इत्येव अवशिष्यते इति। समीचीनं। कथयति तत्र परवल्लिङ्गमिति स्त्रीत्वं। परवल्लिङ्गं क्व? नाम अर्धपिप्पल्यौ इत्यत्र।
एवं खलु पर्वणलिङ्गं द्वन्द्वतत्पुरुषयोः अर्धपिप्पल्यौ इत्यत्र तत्पुरुषः वर्तते खलु, अतः तस्य परस्य यल्लिङ्गं वर्तते तदेव लिङ्गं प्रकृते अपि भविष्यति इत्यनेन स्त्रीत्वं भवति। यथा अस्माभिः प्राक्तन उदाहरणेषु दृष्टं, क्व कुक्कुटमयूर्यौ इत्यत्र कथयति, तत्र पर्वलिङ्गमिति स्त्रीत्वं, तस्य स्त्रीलिङ्गतया तद्विशेषणस्य अपि समीचीनं परवल्लिङ्गमिति स्त्रीत्वं, नाम अर्धपिप्पल्यौ इत्यत्र यत् स्त्रीलिङ्गत्वं प्रयुक्तं वर्तते, तस्य यल्लिङ्गं वर्तते, तस्य च यद् विशेषणं वर्तते, तद् इति यद् अवशिष्टं वर्तते शेषं कृत्वा, तस्यापि परवल्लिङ्गत्वविधानेन स्त्रीत्वमेव भवति। साक्षात् तथैव यथा अस्माभिः कुक्कुटमयूर्यौ इत्यत्र चिन्तितं तद्वत्। समीचीनं। कथयति, तस्य त्यदादितशेषे इति पुन्नपुंसकत्वं प्राप्तं निषिध्यते। तस्य तर्हि त्यदादितशेषे पुन्नपुंसकत्वं लिङ्गवचनानि इति प्राप्तं भवति। अत्र नपुंसकलिङ्गमपि विग्रहे पठितमासीत्, अतः तस्य लिङ्गं प्रकृते प्राप्तं भवति, तद् निषिध्यते। केन निषिध्यते? अद्वन्द्वतत्पुरुषविशेषणानामिति वक्तव्यम् इत्यनेन निषिध्यते। अतः द्विवचने एव भवति, द्विवचने ते इति प्रयोगः स्त्रीलिङ्गे एव भवति, यः अर्धपिप्पल्यौ इत्यस्य तत्पुरुषस्य विशेषणरूपः वर्तते। समीचीनम्। एवञ्च कथयति, ते इति स्त्रीलिङ्गमेव सिद्ध्यति इति। अग्रे कथयति, यद्यपि स्त्रीत्वे नपुंसकत्वे वा ते इति द्विवचनस्य न कोऽपि विशेषः, नपुंसकलिङ्गे अपि ते एव भवति, स्त्रीलिङ्गे अपि ते एव भवति। अतः प्रकृते अवशेषः, प्रकृते स्त्रीलिङ्गं वा भवतु नपुंसकलिङ्गं वा भवतु, अवशिष्य रूपं तु ते इत्येव खलु भविष्यति। कथयति, न कोऽपि विशेषः, तथापि अर्धपिप्पल्यः ताः इत्युदाहार्यम्। बहुवचने अत्र उदाहरणं स्वीकर्तव्यं, तदा स्पष्टता भविष्यति। समीचीनम्। अर्धपिप्पल्यं कथं तर्हि विग्रहः? पिप्पल्यर्धम् अर्धपिप्पली इति। अतः ताः तदा रूपे भेदः आगमिष्यति। अर्धपिप्पल्यः ताः, तदा यदि नपुंसकस्य रूपं स्वीकरिष्यामः तानि, तर्हि अनिष्टं भविष्यति। अतः बहुवचनस्य अत्र प्रयोगं रूपं स्वीकुर्मः, तदा इतोपि स्पष्टता भविष्यति। तदा किं कथयति, विग्रहं तदा विशेषणानां विग्रहः कथं कर्तव्यः तद् कथयति, तच्च सा चेति विग्रहः, एवं रीत्या तत्र विग्रहः कर्तव्यः इति। समीचीनम्। इति तु तत्पुरुषपक्षे व्याख्यात्रा उक्तः कश्चन विचारः। अत्र मम कः संशयः जायते, विग्रहाः दर्शिताः खलु, अर्धपिप्पली च पिप्पल्यर्धञ्च, तच्च सा च ते इति, अपि च अत्र तच्च सा चेति। एषः विग्रहः तु द्वन्द्वे खलु भवति, एतादृशः विग्रहः तत्पुरुषेण खलु भवति। अस्तु, यस्य एतानि विशेषणरूपाणि वर्तन्ते, कानि? तद् सा, तद् सा इति वा, तच्च सा इति इत्यत्र वा, तच्च सा च इति, यस्य इमानि विशेषणानि रूपाणि भवन्ति, तेषु तत्पुरुषः स्यान् नाम। समीचीनं। परन्तु तत्पुरुषानन्तरम् अत्र विग्रहः कः दृश्यमानः वर्तते? द्वन्द्वस्थः एव खलु विग्रहः दर्श्यमानः वर्तते। अतः तच्च सा कोऽर्थः? नाम पिप्पल्यर्धं अर्धपिप्पली इति। तत्र एकशेषादिकं कथम् इत्यपि चिन्तनीयं वर्तते। पुनः तत्पुरुषस्थान् शब्दान् स्वीकृत्य ततः परं द्वन्द्वसमासरूपेण अत्र विग्रहं कृत्वा तत्र प्राप्तिं प्रदर्शयति, ततः एकशेषं प्रदर्श्य त्यदादितशेषे इत्यादि वार्तिकस्य प्राप्तिं प्रदर्श्य अद्वन्द्वतत्पुरुष इत्यत्र तत्पुरुषस्य उदाहरणत्वेन अत्र यन्निषेधः उच्यमानः वर्तते, तत्र किञ्चित् समन्वयनस्य क्लेशम् अनुभवामि अहं। भवन्तः श्रोतारः तत्र किं कथयन्ति इति भवतां प्रतिस्पन्दस्य प्रतीक्षायाम् अहं भविष्यामि। अतः व्याख्यातुः अनुसारं मया व्याख्यातम्। अग्रे कश्चन संशयः विशेषः यदि भवेत् तर्हि वयं निश्चयेन अत्र चर्चां करिष्यामः। भवतु नाम इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः।
अग्रिमं सूत्रं भवति ग्राम्यपशुसङ्घेष्वतरुणेषु स्त्री इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे त्रीणि पदानि सन्ति। ग्राम्यपशुसङ्घेषु सप्तमी विभक्तेः बहुवचनान्तमिदम्। अतरुणेषु प्रथमा विभक्तेः एकवचनान्तमिदं। स्त्री इत्यपि प्रथमा विभक्तेः एकवचनान्तं भवति। क्षन्तव्यः अतरुणेषु इति सप्तमी विभक्तेः एकवचनं न बहुवचनं। यथा ग्राम्य पशुसङ्घेषु इति सप्तमी विभक्तेः बहुवचनं वर्तते, तद्वत् अतरुणेषु इत्यपि सप्तमी विभक्तेः बहुवचनं वर्तते। स्त्री इति प्रथमा विभक्तेः एकवचनम् अस्ति। समीचीनम्। अस्तु, सूत्रार्थप्रपञ्चमपि प्रविशामः। ततः परं सूत्रार्थकरणाय येषां पदानां तत्र समन्वयनमपेक्षितं, व्युत्पत्तिः अपेक्षिता अथवा विग्रहादिकं यदस्ति तत् पश्यामः। प्रथमं पदं ग्राम्यपशुसङ्घेषु इति। तत्रापि ग्राम्यशब्दः पूर्वं प्रयुक्तः। तस्य कः अर्थः इति चेत् ग्रामे भवाः ग्राम्याः इति। नाम ग्रामे ये भवाः भवन्ति ये ते ग्राम्याः इत्युच्यन्ते। तत्र ग्रामशब्दात् ग्रामाद्यखयम् इत्यनेन सूत्रेण यत् इति प्रत्ययः विधीयते। ग्रामय ग्राम्य इति। अस्तु, तर्हि ग्रामे यः भवः, यः जायते, यः भवति, सः ग्राम्यः भवति इति अस्माभिः अर्थः ज्ञातः। कथं विग्रहः कर्तव्यः प्रथमस्य पदस्य? ग्राम्याश्च ते पशवश्च ग्राम्यपशवः खलु। अत्र कर्मधारे तत्पुरुषः वर्तते। ततः ग्राम्यपशूनां सङ्घाः, सङ्घः नाम अत्र समूहः, ग्राम्यपशूनां सङ्घाः ग्राम्यपशुसङ्घाः तेषु ग्राम्यपशुसङ्घेषु इति सप्तमीविभक्तेः बहुवचनान्तम् इत्थं विगृह्यते। तत्र अग्रिमं पदम् अतरुणेषु। तत्रापि विग्रहः ज्ञातव्यः। न तरुणेषु न विद्यन्ते तरुणाः येषु सङ्घेषु ते अतरुणाः सङ्घाः अथवा अतरुणाः ग्राम्यपशुसङ्घाः तेषु अतरुणेषु इति। अत्रापि बहुव्रीहिः अस्ति। नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति, अपुत्रः इतिवत्। अतः अतरुणेषु इति यत्पदं वर्तते तत्पदं ग्राम्यपशुसङ्घेषु इत्यस्य पदस्य विशेषणपदं भवति। स्त्री इति प्रथमान्तमिति तु उक्तमेव, तृतीयं पदं। तत्र उच्यते अनुवृत्तिविषये। सरूपाणाम् एकशेष एकविभक्तौ इत्यतः शेषः इत्यनुवर्तते। समीचीनम्। इदानीम् अर्थप्रपञ्चः प्रवेष्टव्यः। कथयति इह व्याख्यातारं पश्यन्तु। ग्राम्यपशु एष्विति सूत्रार्थं द्रष्टव्यमित्यर्थः। एषु केषु ग्राम्यपशुसङ्घेषु अतरुणेषु इत्यर्थः। सः विवक्षायां स्त्री शिष्यते। सः विवक्षायां प्रकृते या स्त्री भवति सा शिष्यते। कथयति एष्विति इत्यस्य अर्थं कथयति तरुणभिन्नेषु ग्राम्याणां पशूनां सङ्घेषु इत्यर्थः। नाम ग्रामे भवाः ये पशवः तेषां समूहाः, परन्तु कीदृशाः ते पशवः? अतरुणाः, तरुणभिन्नाः, तरुणाः न, तरुणभिन्नाः ते पशवः स्युः इत्यर्थः। समीचीनम्।
अग्रे कथयति इह अनपुंसकेन इत्यनुवर्तनादाह। नपुंसकमनुपुंसकेन इत्यपि प्रकृते अनुवर्तते। किं कथयति इह अनपुंसकेन इति अनुवर्तनादाह। नपुंसकमनुपुंसकेन एकवच्यास्यान्यतरस्याम् इत्यतः अनुपुंसकेन इत्यपि अनुवर्तते इति कथयति। अस्तु, किमाह पुमान् स्त्रिया इत्यस्य अपवादः इति। पुमान् स्त्रिया तत्र यत्र पुल्लिङ्गस्थम् एकं भवति, स्त्रिया सह उक्तौ पुमान् शिष्यते इति तत्र उच्यते, परन्तु प्रकृते तु पुमान् न शिष्यते, स्त्री शिष्यते। तर्हि अनपुंसकेन इत्यस्य प्रकृते अनुवर्तनस्य किं प्रयोजनं, यद् व्याख्यात्रा उच्यमानं वर्तते इत्यपि एकः जिज्ञासायाः विषयः। सूत्रार्थं पश्यन्तु। येषु सह विवक्षायां स्त्री अवशिष्यते। अस्तु, पुमान् स्त्रिया इत्यस्य अयम् अपवादः। अस्तु, नाम स्त्री अवशिष्यते, पुमान् न अवशिष्यते, स्त्री अवशिष्यते। तर्हि किं कथितम्, इह अनपुंसकेन, नपुंसकम् अनपुंसकेन इति इत्यादिना सूत्रेण इति अनुवर्तनादाः, नाम तस्य अनुवर्तनं भवति इति। तस्य अनुवर्तनस्य प्रयोजनमस्ति वा न वा इति तु अग्रे द्रष्टव्यम् अस्ति। यतः कुतः वदन्नस्मि, उदाहरणेषु अस्माभिः पुल्लिङ्गस्थः प्रयोगः, पुल्लिङ्गस्थं पदमपि द्रक्ष्यते, स्त्रीलिङ्गस्थम् अपि द्रक्ष्यते। तत्र पुल्लिङ्गस्त्रीलिङ्गयोः मध्ये स्त्री अवशिष्यते। विशेषेण यदि अनपुंसकस्य एव अत्र ग्रहणं कृतं स्यात् तर्हि तु उदाहरणेषु पुल्लिङ्गस्थाय पदाय अवसरः एव न लभ्येत। एवं खलु? अस्तु, तर्हि पुमान् स्त्रिया इत्यस्य अयम् अपवादः भवति। भवतु नाम उदाहरणं प्रविशामः। उदाहरणमस्ति गावः इमाः। मूले उक्तं गाव इमाः। गाव इत्यत्र शाकल्ये लोपः वर्तते। समीचीनं। विग्रहं कुर्वन् अस्ति। विग्रहं कथं कुर्वन् अस्ति पश्यन्तु। गौश्च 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 इति पुल्लिङ्गस्त्रीलिङ्गेषु अत्र यं कमपि एकं पुल्लिङ्गस्थं स्वीकुर्वन्तु। गौश्च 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 इत्यत्र। किञ्च यं कमपि एकं स्त्रीलिङ्गस्थं स्वीकुर्वन्तु। यतः गोशब्दस्य रूपसाम्यात् तत्र पुल्लिङ्गे स्त्रीलिङ्गे वा व्यत्यासो नैव अस्ति। समीचीनम्। अतः कथयति इति पुल्लिङ्गस्त्रीलिङ्गेषु गोशब्देषु सह विवक्षितेषु, नाम सह तेषां सह विवक्षा यदा क्रियते तदा, अथवा द्वन्द्वकर्तव्यतायाः विवक्षा यदा क्रियते तदा पुमान् स्त्रिया इत्येतद् बाधित्वा स्त्री शिष्यते इति भावः। समीचीनं। तर्हि तत्र गावः इति स्त्रीलिङ्गे एव भवति, तस्य विशेषणं च इमाः इति इत्यपि स्त्रीलिङ्गे एव भवति इत्यर्थः। समीचीनम्। अग्रे कथयति ननु स्त्रीशेषे पुंशेषे वा न कोऽपि रूपभेदः इत्यतः। किं भोः, स्त्रीलिङ्गस्य अवशेषः भवतु नाम गावः इति यथा रूपम् आयातं तद्वदेव पुल्लिङ्गे अपि गावः इत्येव खलु भवति। कः रूपभेदः, कः व्यत्यासः, यः कोऽपि शिष्यतां, यस्य कस्यापि शेषः भवतु नाम कः भेदः इत्यतः आह इमाः इति। नाम तद्भेदज्ञापनाय किं कथितवान् इमाः इति। कुतः अग्रे पश्यतु किं कथयति। अनुप्रयोगे रूपभेदः फलमिति भावः। यस्य अनुप्रयोगः क्रियते विशेषणत्वेन तत्र तु रूपभेदः अस्ति भोः। पुल्लिङ्गे तु इमे इति भवति, स्त्रीलिङ्गे इमाः इति भवति। अतः गावः इत्यत्र रूपभेदः न स्यात् नाम, परन्तु तस्य अनुप्रयुक्ते विशेषणपदे तु स्त्रीलिङ्गत्वमेव अपेक्षितं। यद्यपि स्त्रीलिङ्गत्वं गावः इत्यत्रापि अपेक्षितं,
स्त्रीलिङ्गत्वमेव अपेक्षितमिति कृत्वा अनुप्रयोगे तत्र रूपभेदः भवति इति फलं तत्र अवगन्तव्यम्। समीचीनं। प्रकारान्तरेण अपि अत्र वक्तुं शक्यते। गावश्च वृषभाश्च गावः इमाश्चरन्ति। गौः एव इत्येव शब्दः स्वीकृतः इति नास्ति। गौश्च वृषभाश्च वृत्तिकारेण तथैव स्वीकृतः वर्तते। गौश्च वृषभाश्च गावः इमाः चरन्ति। तत्र तु सर्वथा एव स्पष्टता जायते। एवमग्रे वृत्तिकारेण अपरमुदाहरणं स्वीकृतं महिषाश्च महिष्यश्च। महिषाश्च महिष्यश्च महिष्यः एवं खलु। महिष्यः इमाः चरन्ति इति तत्र उदाहरणं स्वीकृतम्। अस्तु, बहु नाम अग्रे कथयति त्यदादितशेषे इति न भवति। इदानीं प्रवर्तते खलु तस्य यथा पूर्वम् अस्माभिः प्रवृत्तिः दृष्टा क्व कुक्कुटमयूर्यौ इत्यत्र अथवा अर्धपिप्पल्यौ इत्यत्र कस्य त्यदादितशेषे पुंनपुंसकतो लिङ्गवचनानि। परन्तु तत्र तु निषेधः पठितः कः अद्वन्द्वतत्पुरुषयोर्विशेषणानाम् इति वक्तव्यम् इति। तर्हि प्रकृते तु द्वन्द्वसमासः एतावता न कृतः वर्तते। क्व गावः इमाः। वस्तुतः द्वन्द्वस्य अपवादः एकशेषः सत्यं, परन्तु द्वन्द्वविधानं कृत्वा ततः परम् एकशेषः प्रवर्तते इति नास्ति। इति कुतः नास्ति अग्रे स्पष्टीभविष्यति अचिरेण। अस्य प्रकरणस्य अन्ते एव स्पष्टीभविष्यति सः विषयः। एवं खलु। अतः किमुक्तवान् त्यदादितशेषे इति न भवति। कुतः न भवति? गावः इमाः इति भाष्यप्रयोगात् इत्याहुः। भाष्ये गावः इमाः इति प्रयोगः कृतः वर्तते। अतः तत्प्रयोगवशात् त्यदादितशेषे पुंनपुंसकतो लिङ्गवचनानि इति अत्र न प्रवर्तते। तर्हि भाष्यस्य एव प्रामाण्यं कुतः स्वीकर्तव्यम्? अद्वन्द्वतत्पुरुषविशेषणानाम् इति कुतः नोच्यते इति चेत् प्रकृते द्वन्द्वसमासः नास्ति। क्व गावः इमाः प्रकृते एकशेषः एव अस्ति। द्वन्द्वसमासस्य तु उदाहरणानि अस्माभिः दृष्टानि कुक्कुटमयूर्यौ इमे अर्धपिप्पल्यौ ते इत्यादीनि। प्रकृते द्वन्द्वसमासः एव नास्ति। तर्हि अद्वन्द्वतत्पुरुष इत्यादिकस्य प्रकृते प्रवृत्तिरपि न भवति। अतः भाष्यस्य गावः इमाः प्रयोगमादाय एव त्यदादितशेषे पुंनपुंसकतो लिङ्गवचनानि इत्यस्य निवृत्तिः तत्र क्रियते। समीचीनम् इति तत्र उदाहरणविचारः एतावता कृतः। इदानीं प्रत्युदाहरणचर्चा करिष्यते। प्रत्युदाहरणचर्चायां किं कथयति चेत् तत् पश्यन्तु। पृच्छति ग्राम्य इति किं मूले। ग्राम्यः इति कुतः उक्तः इति पदं कुतः उच्यते इति पृच्छते। तर्हि तत्र कथयति रुरवः इमे इति। रुरुः कृष्णाख्यो मृगः। तस्य स्त्रीलिङ्गे अपि तथैव रूपं रुरुः। गावः गावः तद्वत् अत्र अपि तद्वदेव धेनुवत् रूपाणि स्त्रीलिङ्गे भवेयुः। अतः रुरुः नाम कृष्णाख्यः मृगः कथयति अग्राम्यपशुत्वान्न स्त्री शिष्यते। अत्रापि विग्रहः एवं कर्तुं शक्यते। कथं रुरवश्च रुरवश्च रुरवश्च। तर्हि तत्र कश्चन एकः पुमान् भवति अथवा कौचन द्वौ पुमांसौ भवतः एका स्त्री भवति। तर्हि तयोः तत्र स्त्री नावशिष्यते। कुतः नावशिष्यते? यतः प्रकृते रुरवः ये सन्ति तेन ग्राम्याः। यथा गावः ग्राम्याः भवन्ति, महिष्यः ग्राम्याः भवन्ति, तद्वत् इमे रुरवः ग्राम्याः न सन्ति। एते तु कृष्णाख्याः मृगविशेषाः सन्ति ये च वने एव भवन्ति। वने भवानां तु ग्राम्यत्वं न अग्राम्यत्वं भवति। अतः कथयति अग्राम्यत्वान्न स्त्री शिष्यते। किन्तु पुमान् स्त्रिया इति एकशेषः तेन अत्र पुमान् एव अवशिष्यते। ततश्च फलं किं? ततश्च अनुप्रयोगे इमे इति पुल्लिङ्गत्वम् एव। अतः रुरवः इमे इति।
रुरवः इमाः इति तु न भवति, यथा गावः इमाः इति तद्वत्तु न भवति इत्यर्थः। समीचीनम् इति प्रथमं प्रत्युदाहरणम् उपात्तं। ततः परं किं कथयति पश्यन्तु, अग्रिमं प्रत्युदाहरणं पश्यन्तु। किम् अस्ति, किं पृच्छति? पशुग्रहणं किं? पशुग्रहणं कुतः? ग्रामे पशूनां सङ्घः अपेक्षितः। सङ्घो नाम समूहः। तत् कुतः? तर्हि ग्राम्यपशुसङ्घेषु तरुणेषु स्त्री इत्यत्र पशुग्रहणं यदि न क्रियेत तर्हि ग्राम्यसङ्घेषु तरुणेषु स्त्री इति सूत्रं स्यात्। तर्हि ग्राम्याः तु ब्राह्मणाः अपि भवन्ति, ब्राह्मणाः पशवः न भवन्ति, एवं खलु? तर्हि तत्रापि स्त्रियः एव अवशेषः स्यात्। तर्हि कथयति ब्राह्मणी च ब्राह्मणाश्च इति विग्रहः कथयति अपशुत्वान्न स्त्री शिष्यते। ब्राह्मणाः पशवः भवन्ति वा? न खलु। ब्राह्मणाः तु उत्तमाः भवन्ति। आम्, यः ब्राह्मण इति वर्णं नाम्ना स्वीकृत्यापि पशुत्वम् आचरति सः तु ब्राह्मणः न, सः तु दुष्टः। परन्तु वास्तवतया यः अयं ब्राह्मणः इति वयं यस्मै वदामः सः तु पशुः न, सः तु भूदेवः। भुवि विचरन् कश्चन देवः। कुतः? यतः ब्राह्मणत्वं सरलं न भवति। ब्राह्मणत्वं नाम तपः, ब्राह्मणत्वं नाम त्यागः, ब्राह्मणत्वं नाम सारल्यं, ब्राह्मणत्वं नाम उपासना, वैदिकत्वं, धर्मः इत्यादि। अस्तु, भवतु नाम, सः विषयः भिन्नः। अतः आयान्तु अपशुत्वान्न स्त्री शिष्यते, किन्तु पुमान् स्त्रियः इति एकशेषः। अन्यथा ब्राह्मण्यः इमाः इति स्यात्। ब्राह्मणी च ब्राह्मणाश्च इत्यस्य शेषत्वेन ब्राह्मण्यः इमाः इति स्यात्। किन्तु तथा न, तत्र पुंसः एव शेषः भवति इति कृत्वा तत्र पशुग्रहणं कृतं। ब्राह्मणाश्च पुनः पशवः इति शेषोऽपि न भवति, स्त्रीशेषोऽपि न भवति, अपि तु पुमान् स्त्रियः इत्यनेन पुंस एव शेषः भवति। अतः ब्राह्मणाः इमे इति तत्र पुल्लिङ्गे वर्तते इत्युच्यते। स्पष्टम् इति इदं प्रत्युदाहरणं दृष्टम्। अग्रे पुनः प्रत्युदाहरणं वर्तते। अपि च केचन सैद्धान्तिकाः विचाराः इतोपि सन्ति। तान् सर्वान् अपि विचारान् वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्य तावत् एतावदेव वयं पठिष्यामः। अतः ग्राम्यपशुसङ्घेषु तरुणेषु स्त्री इति सूत्रं प्रवर्तते। एतत् सूत्रं भवन्तः पठन्तु। पठित्वा वयं अत्रत्यां स्पष्टतां कुर्मः। अस्य सूत्रस्य उदाहरणे अवशिष्टानि सन्ति यानि प्रत्युदाहरणानि, तेषां चिन्तनं कृत्वा पुनः एकं वार्तिकम् अस्ति। ततः सर्वान्ते तत्र केचन विशिष्टाः विचाराः सन्ति एकशेषसम्बद्धाः, तेपि अस्माभिः अग्रिमपाठे विचारयिष्यन्ते। अतः एतावत् भवन्तः दृढं कुर्वन्तु। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।